तत्सत्। ॐ श्री जगदम्बिकायै नमः। या देवी सर्वभूतेषु शक्तिरूपेण संस्थिता नमस्तस्यै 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 नमो नमः। ॐ ऐं ह्रीं क्लीं चामुण्डायै विच्चे। सृष्ट्वाखिलं जगदिदं सदसत्स्वरूपं शक्त्या स्वधा त्रिगुणया परिपाति विश्वं। संहृत्य कल्पसमये रमते तथैका तां सर्वविश्वजननीं मनसा स्मरामि। आइ हम गायत्री सहस्रनाम स्तोत्र तथा ओहिसँ हमर ओकर पाठ कयलासँ जे फल हेतै से ताहि सम्बन्धमे हम से किछु हिन्दीमे से हम कहै छी आ तकर बाद स्तोत्रके पाठ करब। अपने लोकनि सावधान पूर्वक आधो श्लोक जे सुनि लेबै तकर कल्याण भऽ जायत। नारायण, आब हम पाठ शुरू करै छी। ओ आदिमे नारद जी आ भगवान नारायणके से प्रश्न उत्तर छनि। जेना नारद जी भगवान नारायणसँ पुछलखिन हेँ, सभी धर्मों को जानने वाले तथा सभी शास्त्रों में निष्णात हे भगवान, मैंने आपके मुख से स्तुतियों, स्मृतियों तथा पुराणों से संबद्ध सभी प्रकार के पापों का नाश करने वाला यह रहस्य सुन लिया, जिससे विद्या की प्राप्ति होती है। हे देव, किसके द्वारा ब्रह्मज्ञान प्राप्त होता है और मोह मोक्ष का साधन क्या है? हे कमल नयन, किस साधन से ब्राह्मण को अन्य ब्राह्मण, क्षत्रिय, वैश्य और शूद्र ये चारों वर्णों को उत्तम गति मिलती है? किससे मृत्यु का नाश होता है और किसके आश्रय से मनुष्य को यह लोक तथा परलोक में उत्तम फल प्राप्त होता है? इस संबंध में प्रारंभ से लेकर संपूर्ण बातें विस्तार पूर्वक बताने की कृपा कीजिए। इतने इतने प्रश्न के बाद श्री नारायण जी बोले, हे महाप्राज्ञ, हे अनघ, आपको साधुवाद है जो आपने इतनी उत्तम बात पूछी है। सुनिए, मैं प्रयत्न पूर्वक गायत्री के दिव्य तथा मंगलकारी 1008 नामों वाले सर्वपापहारी स्तोत्र का वर्णन करता हूँ। पूर्व काल में सृष्टि के आदि में भगवान ने जिसे कहा था वही मैं आपको बता रहा हूँ। इस 1008 नाम वाले स्तोत्र के ऋषि ब्रह्मा जी कहे गए हैं। अनुष्टुप इसका छंद है तथा भगवती गायत्री इसकी देवता कही गई है। हल अर्थात व्यंजन वर्ण इनके बीज और स्वर इसकी शक्तियाँ कही गई है। मातृका मंत्र के 6 अक्षर ही इसके 6 अंगन्यास और करन्यास कहे जाते हैं। अब साधकों के कल्याण के लिए देवी का ध्यान बताता हूँ। रक्त, श्वेत, पीत, नील एवं धवल वर्ण वाले मूर्खों के से संपन्न 3 नेत्रों से देवी देदीप्यमान विग्रह वाली, रक्त वर्ण वाली, नवीन रक्त पुष्पों की माला धारण करने वाली, अनेक मणि समूहों से युक्त कमल के आसन पर विराजमान, अपने 2 हाथों में कमल और कुंडिका एवं अन्य 2 हाथों में बल तथा अक्षमाला धारण करने वाली, कमल के समान नेत्रों वाली, हंस पर विराजमान रहने वाली तथा कुमारी अवस्था से संपन्न भगवती गायत्री की मैं उपासना करता हूँ। देवी के सहस्त्र नाम इस प्रकार कहे गए हैं, वो संस्कृत में है, वह मैं आप लोगों के समक्ष उपस्थित कर रहा हूँ। नारद उवाच। भगवन् सर्वधर्मज्ञ सर्वशास्त्र विशारद श्रुति स्मृति पुराणानां रहस्यं त्वन्मुखाच्छ्रुतं सर्वपापहरं देव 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 केन विद्या प्रवर्तते केन वा ब्रह्मविज्ञानं किं वा मोक्षसाधनं ब्राह्मणानां गतिः केन केन वा मृत्युनाशनम् ऐहिका मुष्मिकफलं केन वा पद्मलोचन वक्तुमरसशेखेन सर्वं निखिलमादितः श्रीनारायण उवाच। साधु साधु महाप्राज्ञ सम्यक् पृष्टं ते अनघ शृणु वक्ष्यामि तत्त्वेन गायत्र्यष्टसहस्रकं नाम्नां शुभानां दिव्यानां सर्वपापप्रणाशनम्। सृष्ट्यादौ यद्भगवता पूर्वं प्रोक्तं विनीतया अष्टोत्तरसहस्रस्य ऋषिर्ब्रह्मा प्रकीर्तितः छन्दोऽनुष्टुप् तथा देवी गायत्री देवता स्मृता। हलो बीजानि तस्यैव स्वराः शक्तैरिताः अङ्गन्यासकरन्यासावदुच्यते मातृकाक्षरैः। अथ ध्यानं प्रवक्ष्यामि साधकानां हिताय वै। रक्तश्वेत हिरण्यनीलधवलैर्युक्तां त्रिनेत्रोज्ज्वलां रक्तां रक्तनवस्रजं मणिमयैर्युक्तां कुमारीमिमां गायत्रीं कमलासनां करतलव्यानभ्य कुण्डाम्बुजां पद्माक्षीं च वरस्रजं तदधितिं हंसाधिरूढां भजे। या अचिन्त्या लक्षणा व्यक्ता प्यर्थमातृमहेश्वरी अमृतारणव मध्यस्था त्यजिता चापराजिता अणिमादिगुणाधारा त्यर्कमण्डल संस्थिता अजरा परा धर्मा अक्षसूत्रधरा धरा आकारादि क्षकारान्ता परिखर्वर्गभेदिनी अञ्जनाद्रि प्रतीकाश व्यञ्जनाद्रिनिवासिनी अदितिश्चाजपा विद्या प्यरविन्दनिभेक्षणा अन्तर्बहिस्थिता विद्या ध्वंसिनी चान्तरात्मिका अजा चाज मुखावासा प्यरविन्द निभानना अर्धमात्रार्थ दानज्ञा परिमण्डल मर्दिनी असुरघ्नि हेमावास्या प्यलक्ष्मी घ्न्यन्त्यजार्जिता आदिलक्ष्मीश्चादिशक्तिः राकृतिश्चायतानना आदित्यपरिवाचा प्रादित्य परिसेविता आचार्या वर्तनाचाराप्यादिमूर्तिनिवासिनी आग्नेयी चाम्री चाद्या चाराध्या चासनस्थिता आधारनिलयाधारा चाकाशान्तनिवासिनी आद्याक्षरसमायुक्ता चान्तराकाशरूपिणी आदित्यमण्डलगता चान्तरध्वान्तनाशिनी इन्दिरा चेष्टदा चेष्टा चेन्दी वर्णभेक्षणा इरावती चेन्द्रपदा चेन्द्राणी चेन्द्ररूपिणी क्षिपोद्बन्धसंयुक्ता चेखुसन्ध्यानकारिणी इन्द्रनीलसमाकारा चेरा पिङ्गलरूपिणी इन्द्राणी चेश्वरी देवी चेहात्रय विवर्जिता उमा चोखा हिडुनिभा उर्वारुकफलानना उरुप्रभा चोरुमती हिडुपा हिडु मध्यगाम ऊर्ध्वं चाप्युर्धकेशी चाप्यूर्ध्वाधोगतिभेदिनी ऊर्ध्वबाहुप्रिया चोर्मी मालाबाकग्रन्थदायिनी ऋतं चर्चिर्ऋतुमतीय ऋषिदेव नमस्कृता ऋग्वेदार्जुनहर्त्री च ऋषिमण्डलचारिणी ऋद्धिदा ऋजुमार्गस्था ऋजुधर्मा ऋतुप्रदा ऋग्वेद निलया सग्वी गुप्तधर्मप्रवर्तिनी लूता। रे वर सम्भूता लुता दिखहारिण्या एकाक्षरा चैकमात्रा चैका चैकैक निष्ठिता ऐन्द्री शैवावतारूढ़ा चैहिका मुस्लिका प्रदा ओंकारा योखधि चोता चोत प्रोत निवासिनी। निवासिनी कुरुबिंद दलाकारा कुंडली कुमुदालया काल जिह्वा करालास्या कालिका काल रूपिणी कमनीय गुणाकांति कलाधारा कुमुदवती कौशिकी कमलाकारा काम कामबार प्रभंजनिया कौमारी करुणा पांगी ककुबंता कई प्रिया केसरी केशव बंता कदम्ब कुसुम प्रिया कालिंदी कालिका कांची कमलोद्भव संस्तुता काममाता कर्तुमती कामरूपा कृपावती कुमारी कुंडलिया किराती कीरवाहना कैकेयी कोकिला करलापा केतकी कुसुम प्रिया कमंडलुधरा काली कर्म निर्मूल कारिणीय कलहंस गति कक्षा कृपा कौतुक मंगला कस्तूरी तिलका कमला करीन्द्र गमना कुहू कर्पूर लेपना कृष्णा कपिला कुहला श्रेया कूटस्था कुधरा कमरा कुक्षिस्था खिल विष्टपा खर्ग खेट करा खरबा खेचरी खगवाहना खट्वांग धारणी ख्याता खगराजोपरिस्थिता खलघ्नी खंडित जरा खंडाख्यान प्रदायनीय खंडेन्द्र तिलका गंगा गणेश गुह पूजिता गायत्री गोमती गो गीता गांधारी गान लोलुपा गौतमी का गामिनी गाभा गंधर्वापसर सेविता गोविंद चरणाक्रांता गुणत्रय विभाखिता गंधर्वी गब्बरी गोत्रा गिरीशा गहना गमी गुहाबासा गुणवती गुरु पाप प्रणाशिनी गुरुवी गुणवती गोहिया गोप्रव्या गुणदायिनी गिरिजा गुह्य मातंगी गरुड़ध्वज वल्लभा गर्भापहारिणी गोदा गोकुलस्था गदाधरा गोकर्ण निलया शक्ता गुह्य मंडल वर्तिनी धर्मदा धनदा घंटा घोर दानव मर्दिनी घृणी मंत्रमयी घोखा घन संपातदायिनी घंटा रव प्रिया प्रघ्राणा घृणी संतुष्ट कारिणी घनादि मंडला घूर्णा घृताची घन बेगिनी ज्ञान धातुमयी चर्चा चर्चिता चारुहासिनी चटुला चंडिका चित्रा चित्र माल्य विभूषिता चतुर्भुजा चारुदंता चातुरी चरितप्रदाह चूलिका चित्र बस्वांता चंद्रमहाकर्ण कुंडला चंद्रहासा चारुदात्री चकोरी चंद्रहासिनी चंद्रिका चंद्रधात्री चौरी चौरा च चंद्रिका चंचद्वाग्वादिनी चंद्र चूड़ा चोर विलासिनी चारु चंदन लिप्तांगी चंचचामर विजिता चारु मध्या चारु गति चंदिला चंद्र रूपिणी चारु होम प्रिया चारबा चरिता चक्र बाहुका चंद्रमंडल मध्यस्था चंद्रमंडल दर्पणा चक्रवाकष्टमी चेष्टा चित्रा चारु विलासिनी चित्स्वरूपा चंद्रवती चंद्रमाश्चंदन प्रिया चोदयित्री चिरप्रज्ञा चातिका चारु हेतुकी छत्रयाता छत्रधरा छाया छंद परिच्छदा छाया देवी छिद्रनखा छन्नेन्द्रिय विसर्पिणीय छंदोनुष्टुप प्रतिष्ठान्ता। छिद्रोपद्रव भेदनीय छेदा छत्रेश्वरी चित्रा छुरिका छेदन प्रिया जननी जन्म रहिता जातवेदा जगन्मयी जाह्नवी जटिला जेत्री जरा मरण वर्जिता जम्बुद्वीपवती ज्वाला जयन्ती जलशालिनी जितेन्द्रिया जितक्रोधा जितामित्रा जगत्प्रिया जात रूपमयी जिह्वा जानकी जगती जरा जयित्री जहनतनया जगत्त्रय केशिनी ज्वालामुखी जपवती ज्वरघ्नी जित विस्तपा जिताकान्तमयी ज्वाला जागृति ज्वरदेवता ज्वलंती जलराज ज्येष्ठा ज्या घोखा स्फोट दिङ्मुखी जम्भिनी जिम्भना जिम्भा ज्वलन्मणि माणिक कुण्डला झिंझिका झन निर्घोखा झंझा मारुत बेगिनी झल्लरी वाद्य कुशला यो रूपा यो भुजा स्मृता टङ्कबाण समायुक्ता टङ्कनी टङ्क भेदिनी टङ्की गणक घोखा टङ्किनी महोरसा टङ्कारकारिणी देवी ठठ शब्द निनादिनी डामरी दाल किनी डिम्भा डुन्डु मारैक निर्जिता डामरी तन्त्र मार्गस्था डमडमरु नादिनी डिण्ढीरव सहा रसत्क्रीडापरायणा ढुण्ढी विघ्नेश जननी ढक्का हस्ता ढिले ब्रजा। नित्यज्ञान निरुपमा निर्गुणा नर्मदा नदीय त्रिगुणा त्रिपदा तन्त्री तुलसी तरु पातरु तरुणा रिपुः त्रिविक्रम पदाक्रान्ता तुरीय परिगामिनीय तरुणादित्य संकाशा तामसी तुहिना तुला त्रिकाला ज्ञान संपन्ना त्रिवेणी चल त्रिलोचना त्रिशक्ति त्रिपुरा तुंगा तुरंग बदना तथा त्रिमिंगिल गिला तीव्रा त्रिश्रोता तामसादिनिया तंत्र मंत्र विशेषज्ञा तन्मध्या त्रिविष्टया त्रिसंध्या त्रिस्तनी तोखा संस्था तालप्रतापिनी तातंकिनी तुखाराभा तुहिना चलवासिनी तंजा तंजाल समायुक्ता तारहारा बलिक्रिया तिल तिल होम प्रिया तीर्था तमाल कुसुमा कृतिः तारकात्रियुता तन्वी त्रिशंकु परिवारिता तलोदरी तिला भूखा ताटंक प्रिय वाहिनी त्रिजटा तित्तिरी कृष्णा त्रिविधा तरुणाकृति तप्त कांचन संकाशा तप्त कांचन भूषणा त्रयंबका त्रिवर्गा च त्रिकालज्ञानदायिनी तर्पणा तृप्तिदा तृप्ता तामसी तुम्बुरु स्तुता तार्क्ष्यस्था त्रिगुणाकाला त्रिभंगी तनुबल्लरी थात्कारी थारवा थामता दोहिनी दीन वत्सला। दानवांत करी दुर्गा दुर्गा सुर निवारिणी देव दिवारात्र द्रौपदी दुन्दुभेस्त्वसना देवयानी दुराभाषा दारिद्र्योद्भेदिनी दिवा दामोदर प्रिया दीप्ता दिग्भाषा दिग्विमोहिनी दंडकारण्य निलया। दण्डिनी देव पूजिता देव वन्द्या विविपदा देखिनी दानवाकृति, देखिनी दानवाकृति। के भाइ देखी तऽ ठीके छौ कि गड़बड़ भेलै। दीनानाथ सुता दीक्षा दैव ता दिव्य रूपिणी धात्री धरा धेनु धारिणी धर्म चारिणी। लाइनमे छै धरम धरा धरा धारा धनदा धन रोहिणी धर्मशीला धनाध्यक्षा धन वेद विशारदा धृतिर्धन्या धृतपदा धर्मराज प्रिया ध्रुवा धूमावती धूमकेशी धर्मशास्त्र प्रकाशनीय नंदा नंद प्रिया निद्रा नीनुता नंदनात्मिका नर्मदा नलिनी नीला नीलकंठ समाश्रया नारायण प्रिया नित्या निर्मला निर्गुणा निधि निराधारा निरुपमा नित्य शुद्धा निरंजना नाद बिंदु कलातीता नाद बिंदु का कलात्मिका नृसिंहिनी नगधरा नृपनाग विभूषिता नरक क्लेश शमनी नारायण पदोद्भवा निर्वद्या निराकारा नारद प्रियकारिणी नाना ज्योति समाख्याता निधिदा निर्मलात्मिका नवसूत्रधरा निचिर निरुपद्रवकारिणी नंदिता नवरत्नाढ्या नैनिखारण्यवासिनी नवनीतप्रिया नारी नीलजीमूत निस्वना निमेखिनी नवीरूपा नीलग्रीवा निशीश्वर्या नामाबलिर्निशुम्भग्नि नागलोक निवासिनी नव जाम्बू नव प्रज्ञा प्रख्या नागलोकाधिदेवता नूपुराक्रांत चरणा नरचित्त प्रबोधिनी निमग्ना रक्तनयना निर्घात समनिस्वना नंदनोद्यान निलया निर्व्यूहो परिचारिणीय पार्वती परमोदारा परब्रह्मात्मिका पुरा पंचकोश विमुक्ता पंचपातकनाशिनी परचित्त विधानज्ञा पंचिका पंचकरूपिणीय पूर्णिमा परमा प्रीति परतेज प्रकाशिनी पुराणी पौरुखी पुण्या पुंडरीक निभेक्षणा पाताल तलनिर्मग्ना प्रीता प्रीति विवर्धिनी पावनी पाद सहिता तेसरा पवनाशिनीय प्रजापति परिश्रांता पर्वतस्तनमंडला पद्मप्रिया पद्मसंस्था पद्माक्षी पद्मसंभवा पद्मपत्रा पद्मपदा पवित्री प्रियभाषिणी पशुपाश विनिर्मुक्ता पुरंध्री पुरवासिनीय पुष्कला पुरखा परमा पारिजात सोमप्रिया पतिव्रता पवित्रांगी पुष्पहासपरायणा प्रज्ञापति सुता पौत्री पुत्रपूज्या पयस्विनीय पतिपाशधरा पंक्तिः पितृलोकप्रदायिनीय पुराणी पुण्यशीला च प्रणतार्ति विनाशिनी प्रद्युम्नजन्नी पुष्टा पितामह परिग्रहा पुंडरीक पुरा भाषा पुंडरीक समानना पृथुजंघा पृथुभुजा पृथुपादा पृथुधरिय प्रबाल शोभा पिंगाक्षी पीतवासा प्रापला प्रसभा पुष्टिदा पुण्या प्रतिष्ठा प्रणबागतिः पंचवर्णा पंचवाणी पंचिका पंजरस्थिता परमाया परज्योति परप्रीति परागति पराकाष्ठा परेशानी पावनी जाबकद्युतिः पुण्यभद्रा परिच्छेद्या। पुष्पहासा सुधरिया पीतांगी पीतवसना पीतसज्जा पिशाचिनीया पीतक्रिया पिशाचघ्निया पाटलाक्षी पटुक्रिया पंचभक्ष प्रियाचारा पूतना प्राणघातिनी पुन्नाग वनमध्यस्था पुण्यतीर्थ निखेविता पंचांगी च पराशक्तिः परमाह्लादकारिणी पुष्पकाण्डस्थिता पूखा पोखिताखिल विष्टपा पानप्रिया पंचशिखा पन्नगोपरिशायिनी पंचमात्रात्मिका पृथ्वी पथिका पशुदोहिनिया पुरान्यायमीमांसा पाटली पुष्पगन्धिनिया पुण्यप्रदा पारदात्री परमार्गैक गोचरा प्रबाल शोभा पूर्णाशा प्रणबा पल्लवोदरीय फलिनी फलदा फल्गो फूतकारी फलकाकृतिः फणीन्द्र भोग शयना फलिमण्डलमण्डिता बाल बाला बहुमता बाला तप निभांशुका बलभद्र प्रिया बंद्या बलबा बुद्धि संयुता। बंदी देवी बिलवती खरिसघ्नी बलिप्रिया बांधवी बोधिका बुद्धिर्बंधूक कुसुम प्रिया बालभानु प्रभाकारा ब्राह्मणी ब्राह्मण देवता बृहस्पति स्तुता वृंदा वृंदावन बिहारिणी बालाकिनी बिलाहारा बिरबाषा बहुदका बहुनेत्रा बहुप्रदा बहुकर्णावतंसिका बाहु बाहु युवा बीज रूपिणी बहुरूपिणिया बिंदुनाद कलातीता बिंदु नारद स्वरूपिणिया बद्ध गोभा गोधांगुली त्राणा बदर्रासन वासिनिया वृंदारका बृहत्स्कंधा बृहती बाणपातिनिया वृंदाध्यक्षा बहुयुता बहुनुता वनिता बहु विक्रमा बद्ध पद्मासनासीना बिल्वपत्र तलस्थिता बोधिद्रुम निरावासा वरिष्ठा बिंदुदर्पणा बाला बाणा सनवती बलबा नल बेगिनिया ब्रह्मांड बहिरंतस्था ब्रह्म कंकर सूत्रिणी भवानी भीषणवती भामिनी भयवहारिणी भद्रकाली भुजंगाक्षी भारती भारताशया भैरवी भीखराकारा भूतिदा भूति मालिनी भामिनी भोग निरता भद्रदा भूरि विक्रमा भूतवासा भृगुलता भार्गवी भूषुरार्चिता भागीरथी भोगवती भवस्था भिखबरा भामिनी भोगिनी भावा भाखा भवानी भूरि दक्षिणा भर्गात्मिका भीमपति भवबंध विमोचनीय भजनीया भूतधात्री रंजिता भुवनेश्वरिया भुजंग बलया भीमा भेरुंदा भागबोधेयिनी माता माया मधुमती मधुजिह्वा मधुप्रिया महादेवी महाभागा मालती मीन रोचना मायातीता मधुमती मधु मधुभामा मधुद्रवा मानवी मनु संभूता मिथिला पुरवासिनी मधुकैटभ संहर्षि मेदिनी मेघ मालिनिया मंदोदरी महामाया मैथिली प्रिया महालक्ष्मी महाकाली महाकन्या महेश्वरिया माहेंद्री। मेरु तनया मंदार कुसुमार्जिता। मंजू मंजीव चरणा मोक्षदा मंजुभाषिणी मधुर द्राविणी मुद्रा मलया मलयान्विता। मेघा मरकतश्यामा माघी मेनकात्मजा महामारी महावीरा महाश्यामा मनुस्मृता मातृका निहिरा भामा मुकुंद पद विक्रमा मूलाधार स्थिता मुग्धा मणिपूरक कामिनिया बायसिनी मृगाक्षी महिखारूढ़ा महिषासुरमर्दिनिया घोर जोग माया जोग गम्या जोगा जौवन काश्रया जौवनी युद्ध मध्यस्था जमुना युग धारिणी भक्षिणी जोग युक्ता च जक्षराज प्रसूतिनी जात्रा जान विधानज्ञा जदुवंश समुद्भवा जकारादि हकारांता जाजुखी जगरूपिणीय जामिनी जोग निरता जातुधान भयंकरीय रुक्मिणी रमणी रामा रेवती रेणुका रति रौद्री रौद्र प्रियाकारा राम माता रति प्रिया रोहिणी राजदास रेवा रमा संजीवलोचना राकेशी रूप संपन्ना रक्त सिंहासन स्थिता रक्त माल्याम्बरधरा रक्तगंधान लेपना राजहंस समारूढ़ा रंभा रक्त बलि प्रिया रमणीय युगाधारा राजिताखिल भूतला रुरुचर परिधाना लक्ष्मी रत्नपालिका रोगेशी रोगशमनी राविणी रोमहर्षिणी रामचंद्र पदाक्रांता रावण छेदकारिणी रत्नावस्वपरिच्छन्ना रसस्था रुक्मभूषणा लज्जाधिदेवता लोला ललिता लिंगधारिणी लक्ष्मी लोला लुप्त विद्या विधा लोकिनी लोक विश्रुता लज्जा लंबोदरी देवी ललना लोकभाषिणी वरदा वंदिता विद्या वैष्णवी विमला कृति बाराई बिरला बरखा बर लक्ष्मी विलासिनी विनता व्योम मध्यस्था बारिजासन संस्थिता वारुणी वेणी संभूता बीतिहोत्रा विरूपिणी वायुमंडल मध्यस्था विष्णुरूपा विधिप्रिया विष्णुपत्नी विष्णुमती विशालाक्षी वसुंधरा वामदेव प्रिया बेला वज्रिणी वसुदोहिनीय वेदाक्षर परिटांगी निजार वाजपेय फलप्रदा बासवी वामजननी वैकुंठ निलया बला व्यासप्रिया वर्म वर्मधरा वाल्मीकि परिसेविता शाकंभरी शिवा शांता शारदा शरणागतिः सातोदरी शुभाचारा शुंभासुरविमर्दिनीय शोभावती शिला शिवाकारा शंकरार्ध शरीरिणीय शोणा शुभा स्या शुभ्रा शिरः संधानकारिणी शरावती शरानंदा शरज्योत्स्ना शुभानना शारभा शूलिनी शुद्धा सबरी सुख वाहना श्रीमती श्रीधरानंदा श्रवणानंददायिनी सर्वाणी सर्वरी वंद्या खड़ भाषा खड़ खड़ ऋतुप्रिया खड़ा भार। स्थिता देवी खरमुख प्रिय कारिणी खरंग रूप सुमति सुरासुर नमस्कृता सरस्वती सदाधारा सर्वमंगलकारिणी सामना सामगान प्रिया सूक्ष्म सावित्री सा श्याम संभवा सर्वा वाम भाषा सदानंदा सुस्तनी सागरांबरा सर्वैश्वर्य प्रिया सिद्धि साधु बंधु पराक्रमा सप्तर्षि सप्तर्षि मंडला लगना सोम मंडल वासिनी सर्वदा सान्द्र करुणा समानाधिक वर्जिता सर्वा सर्वोत्तुंगा संगहीना सद्गुणा सकलेस्तदा सरघा सूर्यतनया सुकेशी सोम संहति हिरण्य हरिणी ह्रींकारी हंसवाहिनी क्षौम वस्त्र परितांगी क्षौम क्षीराब्धितनया क्षमा गायत्री चैव सावित्री पार्वती च सरस्वती। वेदगर्भा वरारोहा श्री गायत्री पराम्बिका इति सहस्रकं नाम्नां गायत्र्याश्चैव नारद। आब ई एतेक 1008 नाम गायत्री के पाठ कयल गेल। एहिसँ होइ छै कि तऽ पुण्य होइ छै। सर्व पापहरम हरेक पापके ई गायत्रीके पाठसँ नाश भऽ जाइ छै। महासम्पत्तिदायकम बहुत सम्पत्ति देबऽवाली ई पाठ छै, स्तोत्र छै भगवतीके। एवं नामानि गायत्र्या स्तोखोत्पत्ति करानि च एहिसँ लोकके सन्तुष्टि भेटै छै। अष्टम्याम च विशेषेण अष्टमी तिथिके ई पाठ कयलासँ अत्यन्त से कल्याण होइ छै। पठितव्यं सह जपं कृत्वा होम पूजा ध्यानं कृत्वा विशेषतः जप करी, ध्यान करी, पूजा करी, पाठ करी भगवतीके। ई कऽ के जस्मै कस्मै निदातव्यम। एहिमे एकटा बात ई छै जे जेना तेना जकरा तकरा ई नहि देल जाय ई गायत्रीके मंत्र। गायत्रिया अस्तु विशेषतः सुभक्ता जे भक्त होथि, जे सुन्दर शिष्य होथि, वक्तव्यम भृगुराय वैय भ्रष्टेभ्यः साधकेभ्यश्च बान्धवेभ्यो न दर्शेत। अपन बन्धु बान्धवो यदि रहए ओ भ्रष्ट रहए तऽ हुनका ई गायत्रीके पाठ नहि देल जाय। चञ्चलापि स्थिरा भूत्वा लक्ष्मी चञ्चल कहबै छथि, परन्तु ई पाठ कयलासँ ओ कमला जे लक्ष्मी से ओहिठाम सदाके लेल निवास करै छथिन। इदं रहस्यं परमं गुजरात गुरुचरं महत् पुण्यप्रदं मनुष्याणां दरिद्राणां निधिप्रदम्। ई रहस्य परम गुह्य माने छै नुका कऽ राखऽवला पुण्यप्रद छै आ मनुष्यके दरिद्राणां निधिप्रदम। दरिद्र लोक जे छै तकरो ई धन देबऽवाली ई पाठ छियै। मोक्षप्रदम मुमुक्षुराम जे मोक्षके इच्छुक छथि हुनका भगवती मोक्ष दै छथिन। कामिनाम सर्व कामदम कामी व्यक्तिके काम दै छथिन। रोगाद वै मुच्यते रोगी जे केओ ई पाठ सुनै छथि ओ रोगसँ मुक्त भऽ जाइ छथि। बद्धो मुच्येत बन्धनात् बान्हल जे छथि से ओ बन्धनसँ मुक्त भऽ जाइ छथि। बाह्य ब्रह्म हत्या सुरापान सुवर्णस्ते नराह ब्रह्म हत्या करऽवला आ मदिरा पान करऽवला सुवर्णके चोरी करऽवला जे मनुष्य छथि गुरु तर्पगतो वापी जे गुरु पत्नीके समागम करै छथि ओहो पातकात मुच्यते सकृत एक बेरके पापसँ ई सब मुक्त भऽ जाइ छथि। असत प्रिय असत प्रतिग्रहात् चैव जे केओ असत्य प्रतिग्रह लै छथि, दान लै छथि, ओहिसँ जे अनिष्ट होइ छै सेहो अभक्ष्या भक्षी विशेषतः अभक्ष भोजन करैत ओहूसँ अभक्षके दोष छै से नष्ट भऽ जाइ छै। पाखण्डानृत मुख्येभ्यः पाठनादेव मुच्यते। पाखण्डियो जे छथि ओ झूठ तूठ फूस बाजैवला छथि, ओ हुनको सबके ई पसन्दसँ पाषण्डसँ से ओहो मुक्त भऽ जाइ छथि। इदम रहस्य ममलम मयोक्तम पद्मजोद्भव। भगवान कहै छथिन जे हे ब्रह्माजी, ई रहस्य हम जे अहाँके सुनेलहुँ से ब्रह्म सायुज्यदं नृणाम, ब्रह्म ओ ब्रह्मलोक सायुज ब्रह्मलोकके सेहो जाइ छथि। सत्यं सत्यं न संशय, एहिमे एको रति संशयके बात नहि छै। ई भगवतीके मुँहसँ निकलल जे ई वाणी से सदा सर्वदा सार्थक छै, एहिमे एको रति छल प्रपञ्चके बात नहि छै। भगवती बड़ा जोरदार शब्दमे कहै छथिन जे केओ ई सुनत, ई पाठ करत, ओकरा निश्चित से जतेक हम एकर फल कहलहुँ से सभटा भेटबे करतै, ओहिमे कोनो शङ्का नहि छै। बार बार कहलखिन, एकर मतलब छै जे ओ एकदम सिद्ध भऽ जेतै, ओहिमे कोनो तरहके से दोष नहि रहतै। ई कहैत हम एहि स्तोत्रके से सम्पन्न करऽ लेल जा रहल छी। आ ई पाठ सबके सुनऽके चाही, पढ़ऽके चाही। ओना देवी भागवतसँ लेल गेल ई गायत्रीके से स्तोत्र पाठ अत्यन्त से मनुष्यके कल्याणदायी छै। आ जे केओ श्रद्धा भक्तिसँ ई सुनबो करताह, श्रवण करऽवलाके सेहो अनन्त लाभ हुनका भेटतनि, एहिमे संशये नहि छै। भगवती बार बार कहै छथिन। तेँ ई कहैत हम ओम नमो देव्यै महादेव्यै शिवायै सततं नमः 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 प्रतिभद्रायै नियता प्रणता स्वतां नमस्तस्यै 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 नमो नमः। सावित्री देवीके बारम्बार हमर गायत्री माताके से बारम्बार प्रणाम अछि आ ओ हमरो कल्याण करैत समस्त संसार सुनऽवलाके कल्याण करै छथिन। ई बात तऽ हुनकर अपने मुँहसँ सुनल छै, तेँ हम एहिमे बेसी की कहि सकब। इति श्री श्री जगदम्बिकार्पणमस्तु।